श्री गुरुभ्यो नमः। हरि ओम गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिस्सेदसादनम् प्रणो देवी सरस्वती बाजेभिर्वाजिनीवती धीनामभित्रयवतु। गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरि ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यवौतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तयुषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्या या तवदया नो रुद्रमृडय। या ते रुद्र शिवा तनूरघोरा पापकाशिनी। शयानस्तनुवासन्तमया गिरिशन्ताभिचाकशीः। यामिशुङ्गिरिशन्तहस्ते बिभर्षस्तवे। श्यां गिरिध्रतां कुरु माहि गुंसे पुरुषं जगत्। इवेन वचसात्मा गिरिशाच्चावदामसे। यथा नः सर्वमिद्यगतयक्ष्मगुं सुमना असत्। अद्य वोचदधिवक्ता प्रथमो देव्यो विषये। अहीगुष्टसर्वाञ्चं वयन् सर्वाश्च यातु धान्यः। अहव्यस्ताम्रो अरुणोदबभ्रुः मङ्गलः। ये चेमाकं वृद्धा अभितो दिक्षु श्रुता सहस्रसो वैशाखं हेडहीमहे। असव्यो वसर्पधिनीलग्रीवो विलोहितः। उदैनं गोपादृशन्नदृशन्वदहार्यः। उदैनं विश्वाभूतानि तदृष्टो मृडयासिनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेडुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः। प्रमुञ्च धन्वनस्तमुभयोराग्नियोर्जाम्। यासदेहस्तैजवः पराथा भगवो वप। अवदत्यतनुस्त्वगं सहस्राक्षसतेषु ते। हेरिहल्याणामुखाशिवो नः सुमना भव। विद्यन्धनुर्कवर्धिनो विशल्यो बाणभागुं हुत। अनेशन्नस्येषव आहुरस्य निषङ्गतिः। याते हे धर्मे दुष्टमहस्ते बभूवते तनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय न तथा यदृष्टवे। उमाभ्यामुदते नमो बाहुभ्यां तव धन्वने। हरिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ये दुस्तवारे अस्मन्निदेहितम् शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च गोल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्ट्याय च वेन्याय च नमः सिगत्याय च प्रभाक्याय च। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्।
ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविवन्दनान् मृत्योर्मक्षीयवामृतात् शञ्च मे मयश्च मे प्रियं च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वश्यश्च मे यतश्च मे भगश्च मे धनुर्यञ्च मे यन्ता च मे धर्ता च मे श्रेमश्च मे दशश्च मे विष्णञ्च मे महत्तमदम्बिश्च मे ज्ञात्रञ्च मे सोश्च मे मृदोश्च मे श्रेरञ्च मे लयश्च मरुतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे रामयश्च मे जीवादश्च मे दीर्घायुध्वञ्च मे नमित्रञ्च मे वयञ्च मे सुरञ्च मे हेणञ्च मे हृषाच मे गिरञ्च मे मेधा देवी जुषमाना नागात् विश्वासी भद्रा सुमनस्य माना तया जुष्ठानुदमाना दुरुक्तान् बृहत्पदेम विदते सुवीराः तया जुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रेणुतत्वया तया जुष्टश्चित्रम् विन्दते मधुसानो जुषस्वद्रविणो न मेधे एधाम् महीन्द्रो ददातु मेधाम् देवी सरस्वते एधाम् मे अश्विना उभावा दत्ताम् पुष्करस्रजाम् अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः दैवीः मेधा सरस्वती सा माम् मेधा सुरभिर्जुषतागुस्वा आमहाम् मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्याम् ऊर्जस्वती वयसा बिन्वमाना सा माम् मेधा सुप्रतीका जुषन्ताम् महि मेधाम् मयि प्रजाम् मयि अग्निस्तेजो ददातु महि मेधाम् मयि प्रजाम् मयेन्द्र इन्द्रियम् ददातु महि मेधाम् मयि प्रजाम् महि सूर्यो भ्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि अन्नो हंस प्रचोदयात् न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशो हरेण नागम् नीतम् गुहायाम् विभ्राजते सत्यतयो विशन्ते वेदान्तविज्ञानगुणित्यशास्त्रा सन्न्यासयोगाद्यतयर्कुत्तसत्त्वा ये ब्रह्मलोके दुपरान्तकाले परामृतात् परिमुच्यन्ति सर्वे साखरम् विभावम् परमेश्वरबोधम् यत्पुण्डरीकम् धुरमध्यसक्रस्तम् तत्राविनघ्रम् गगनम् विलोकस्तस्मिन् यदन्तस्तदुपाधितव्यम् यो वेदादौ स्वप्रोक्तो वेदान्ते स प्रतिष्ठितः तस्य प्रकृतिलीनः स यः परः स महेश्वरः यदक्षरः परभ्रष्टम् नात्राहीनम् यद्भवेत् तत्सर्वम् क्षम्यताम् देवनारायणि नमोऽस्तु ते दर्गबिन्दुमात्राणि मदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्वता ईश्वर अपराधसहस्राणि क्रियन्ते हर्निशम् मया दासोऽयमिति मामत्वा क्षमस्वता ईश्वर अन्यथा शरणम् नास्ति त्वमेव शरणम् मम तस्मात् कारुण्यभावेन रक्ष रक्षसा ईश्वर हरिः ओम् तत्सत् साईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओम् गणेश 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 नमो नमामि गणपतियो नमामि गणपतियो
केशव राम साई राम साई राम साई राम साई
कृष्ण विठ्ठले गोपाल कृष्ण विठ्ठले गोविंद कृष्ण विठ्ठले गोपाल कृष्ण विठ्ठले वेणुगोपाल कृष्ण विठ्ठले गोविंद कृष्ण विठ्ठले वेणुगोपाल कृष्ण विठ्ठले जय पांडुरंग समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्त शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।